वामं वाममस्मभ्यगुं सावीरस्मभ्यं वामं वाममस्मभ्यगुं अस्मभ्यगुं सावीरस्मभ्यमस्मभ्यगुं सावीरस्मभ्यमित्यस्माभ्यं सावीरिति सावी वामस्य वामस्य क्षयस्य क्षयस्य हि क्षयस्य देवदेव क्षयस्य हि क्षयस्य देव क्षयस्य देव भूरेर्देव क्षयस्य देव भूरे भाजो धिया धिया वामभाजः वामभाजो धिया वामभाजस्याम वामभाजो धिया वामभाजस्याम वामभाजो वामभाजस्याम वामभाज इति वामभाजः यामेति स्याम विष्णोर्नुकं वीर्याणि नुकं विष्णोर्नुकं वीर्याणि नुकं वीर्याणि वीर्याणि प्रवोचं वोचं प्रवीर्याणि वीर्याणि प्रवोचं प्रवोचं यो वोचं प्रवोचं यः यो वोचं यः पार्थिवानि यो वोचं यः पार्थिवानि यो यः पार्थिवानि विभमे पार्थिवानि यो यः पार्थिवानि विभमे पार्थिवानि विभमे रजागुंसि विभमे पार्थिवानि विभमे रजागुंसि विभमे रजागुंसि यो रजागुंसि विभमे रजागुंसि यः मम इति विममे रजागुंसि यो रजागुंसि यो अस्कभायदस्कभायद् यो रजागुंसि यो अस्कभायद् यो अस्कभायदुत्तरमुत्तरमस्कभायद् यो अस्कभायदुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थम् सधस्थगुं सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणः सधस्थं विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा सधस्थमिति सधस्थम् विचक्रमाणस्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगाय स्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय उरुगायस्त्रेधा त्रेधोरुगायो विष्णोरुगाय स्त्रेधा त्रेधोरुगायो विष्णोः विष्णोरुगाय उरुगायो विष्णोरुगाय विष्णोरुगाय
उरुगाय इत्युरुगायः ललाटं विष्णोर्विष्णोरलाटमस्यसि ललाटं विष्णोर्विष्णोरलाटमसि ललाटमस्यसि ललाटगुं ललाटमसि विष्णोर्विष्णोरसि ललाट